अस्याम ईपीजी पाठशालायां भवतां स्वागतम्। मम नाम डॉक्टर देवेंद्र प्रसाद मिश्रः। अहम श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठस्य वेद विभागे सहायकाचार्योऽस्मि। इतः पूर्वम् अथर्ववेदस्य दुःस्वप्ननाशन सूक्तस्य विषये भवता सम्यक्तया सर्वं पठितम्। इदानीम् एतस्मिन् पाठे भवान् अथर्ववेदस्य रोहित सूक्तोक्त मंत्राणां तत्र उपवर्णितानां विषयाणां च अध्ययनं करिष्यति। वेद संहितानां मध्ये अथर्व संहिता स्वर्ण विषय विशिष्टता मूलकं किमपि वैलक्षण्यं भजत इति परिचितं वेदाध्यायिनां विपश्चिताम्। अथर्ववेदे प्रकार का मंत्रा उपलभ्यन्ते। शांति पौष्टिकायुष्यादि साधन परा मंत्राः प्राचुर्येण सन्निविष्टा दृश्यन्ते, परंतु मारण मोहनाद्यभिचार कृत्या संबंधिनां मंत्राणामपि प्राचुर्यं तत्र समुपलभ्यन्ते। उभयविध मंत्राणां सम्मिश्रणादेव वेदोऽयम् अथर्वांगिरस नामधेयेन सर्वत्र व्यपदिश्यते। अंगिरा मंत्रः अंगिरसः अभिचारो घोरकृत्या विधियुक्तः। प्रत्यंगिरा मंत्रः अथर्वणः शांति पौष्टिक आयुष्य मंत्राः। अनेन कारणेन उभयविध मंत्र संपत्त्या अथर्ववेदं वायुपुराणे द्विशरीर शिरस्कत्वेन स्पष्टमित्थं निर्दिशति। ब्रह्मवेदस्तथा घोरः कृत्या विधिभिरन्वितः प्रत्यंगिरस योगैश्च द्विशरीर शिरो भवत। श्लोकेऽस्मिन् प्रत्यंगिरस योगैश्च इति पदस्य अभिप्रायः अथर्वणो मंत्र एवेति। वेद विशेषणत्वेन प्रयुज्यमानो अथर्व शब्दः ऋग्यजुः सामपद वन्न मंत्र लक्षण परः। निघंटु ग्रंथे अनुपलभ्य मानोपि धुर्वी धातुः पाणिनीय धातु पाठे भ्वादौ हिंसार्थकः परस्मैपदी पठ्यते। अथर्व शब्दस्य निर्वचनं निरुक्ते एवं गोपत ब्राह्मणे च मिलति। थर्व धातुः कौटिल्यार्थः तथा हिंसावाचको अस्ति। अतएव अथर्व शब्दस्यार्थो भवति अकुटिलता वृत्त्या अहिंसा वृत्त्या च मनसः अस्थैर्य प्राप्तिकर्ता व्यक्तिः। अतएव अथर्व शब्दस्यार्थो भवति अकुटिलता वृत्त्या अहिंसा वृत्त्या च मनसः स्थैर्य प्राप्तकर्ता व्यक्तिः। वेद संहितानां मध्ये अथर्ववेद संहिता स्वर्ण विषय विशिष्टता मूलकं किमपि वैलक्षण्यं भजते इति परिचितं वेदाध्यायिनां विपश्चिताम्। अथर्ववेदे द्विप्रकार का मंत्रा उपलभ्यन्ते। शांति पौष्टिकायुष्यादि साधन परा मंत्राः प्राचुर्येण सन्निविष्टा दृश्यन्ते, परंतु मारण मोहन उच्चाटनादि अभिचारिकृत्या संबंधिनां मंत्राणामपि प्राचुर्यं तत्र समुपलभ्यन्ते। उभयविध मंत्राणां सम्मिश्रणादेव वेदोऽयम् अथर्वांगिरस नामधेयेन सर्वत्र व्यपदिश्यते। अंगिरा मंत्रः अंगिरसः अभिचारो घोरकृत्या विधियुक्तः। प्रत्यंगिरा मंत्रः अथर्वणः शांति पौष्टिकायुष्य मंत्रः। अनेन कारणेन उभयविध मंत्र संपत्त्या अथर्ववेदं वायुपुराणे द्विशरीर शिरस्कत्वेन स्पष्ट मित्थं निर्दिशति। ब्रह्मवेदस्तथा घोरैः कृत्या विधिभिरन्वितः प्रत्यंगिरस योगैश्च द्विशरीर शिरो भवत। श्लोकेऽस्मिन् प्रत्यंगिरस योगैश्च इति पदस्य अभिप्रायः अथर्वण मंत्र एवेति। इष्ट प्राप्त्य निष्ठ परिहारयोरलौकिक मुपायं यो ग्रंथो वेदयति स वेदः इति सायणाचार्यैः
ऋग्वेद भाष्य भूमिकायाम उक्तम। अलौकिक पदेन प्रत्यक्षानुमाने व्यावत्यते अनुभूयमानस्य स्रक्चंदन वनितादेरिष्ट प्राप्ति हेतुत्वम औषध सेवा देरनिष्ठ परिहार हेतुत्वंच सिद्धम। तस्माद् लौकिकोपायबोधको वेदिति लक्षणस्य नाति व्याप्तिः। वेदस्य लक्षणं यथा प्रत्यक्षेणानुमित्या वा यस्तु उपायो न बुध्यते एतं विदन्ति वेदेन तस्माद् वेदस्य वेदता इति प्रमाणमपि प्रदर्शितम्। एवं च प्रत्यक्षादिभिः प्रमाणान्तरैर्यो अर्थो अनगवतः तादृशम् अर्थं स्वर्गादिरूपश्रेयः साधिनीभूतं यः शब्दराशिरावेदयति स एव वेद शब्दार्थ इति। अनेनाशयेन मंत्र ब्राह्मणात्मकः शब्दराशिर्वेदः। अलौकिकमुपायं यो ग्रंथो वेदयति स वेद विज्ञाने इति धातोः हलश्चेति सूत्रेण करणे घञ्। विज्ञाने इति धातोः हलश्चेति सूत्रेण करणे घञ् विद्विचारणे इति धातोर्घञ्। विदन्ते धर्मार्थ काम मोक्ष एभिरिति वेदाः। विद्रिलाभे इति धातोर्घञ्। रोहित सूक्तस्य परिचयः। रोहित सूक्तः शौनकीय अथर्ववेदस्य त्रयोदशकाण्डात् उद्धृतः। उदेहि वाजिन् इति सूक्तं रोहित देवताकम्। रोहितः कश्चित् देवः उद्यन् यः सूर्यस्तदात्मकिति ज्ञेयम्। सूक्तेऽस्मिन् रोहित साहचर्येण मरुतः मित्रावरुणौ क्रव्याद् अग्निः सूर्य इत्यादयो देवाः साक्षाददेक स्वरूप भावेन स्तूयन्ते। सूर्याग्नि इन्द्रो अन्यो वा देवाः अप्याहूता वर्णिताश्च। रोहितस्य तथा तत्सम्बन्धि देवानामत्र वर्णे प्रयोजनं राज्यो राष्ट्रस्य भरणम् इति सूक्ति तस्ततो द्रष्टव्यम्। क्वचिन् मन्त्रेषु रोहित पदस्य निर्वचनं रूहो रुरोः प्ररूहो रुरोः द्यावा पृथिवीभ्यां रुरोहेति रोहित इति ध्वनितम्। याज्ञिकास्तु वक्ष्यमाण प्रकारेण विनियुज्यते तद्यथा अर्थकामः उदेहि वाजिन् इत्यादि 20 ऋग्भिरुद्यन्ताम् आदित्यम् उपतिष्ठते। तथा अर्थोत्थापन कामः उक्त 20 ऋग्भिः स्नानं कृत्वा उपतिष्ठते। तथा अर्थ सिद्धि कामः आहत वस्त्र परिधानं कृत्वा उक्ताभिर्ऋग्भिः उपतिष्ठते। तथा अर्थो मम सिद्धेत् एवं कामः ताभिर्ऋग्भिर्वस्त्रम् अभिमन्त्र परिधापयति। तथा विद्रावणादि विषये समन कामः उक्ताभिर्ऋग्भिर्वस्त्रम् अभिमन्त्र्य ददाति। सूत्रितं हि उक्तमेन वाचस्पति लिंगाभिरुद्यन्तमुपतिष्ठते। स्नातो आहतवसनो निक्त्वा हतम् आच्छादयते ददाति इति। उदेहि वाजिन्निति 20 ऋचो वाचस्पतिलिंग इति केशवः। यो रोहितः इति द्वयोर्ऋचोः सलिलगणे पाठः। अतः सलिलैः क्षीरौदनम् अस्नाति मन्थान्तानि सलिलैः सर्वकामः इत्यादौ चास्य विनियोगः। रोहित सूक्ते 14 मंत्राः सन्ति। यत्काम ऋषिर्मन्त्रद्रष्टा वा भवति यस्यां देवतायाम् आर्तपत्यम् इक्षता स्तुतिः प्रयुज्यते सा देवता तस्य मन्त्रस्य भवति। छन्दो अक्षर संख्यावच्छेदकम् उच्यते तावत् तत्र छन्दो अनुक्रमणम्। गायत्रुष्णिगनुष्टुब्रीति पंक्तिष्टुष्टुब् जगत्यति जगति सक्वर्यति सक्वर्यष्ट्यत्यष्टि धृति कृति प्रकृत्या
कृति विकृति संस्कृत्य विकृत्युत कृत्येक विंशतिः छन्दांसीति यत्र सर्वाणि छन्दांसीति वक्ष्यामः तत्र गायत्र्यादीनां सप्त छन्दांसि प्रकृतानि विजानीयात्। रोहित सूक्तोऽयम् अथर्ववेदस्य शौनकीय शाखायाः त्रयोदश काण्डस्य प्रथम सूक्तं वर्तते। उदेहि वाजिनीति सूक्तस्य ब्रह्मा ऋषिः आध्यात्मे रोहितादित्य मरुद्गणाग्निदेवत्याम् उदेहि वाजिन् त्रैष्टुभं यूयमुग्राः इति तिस्रः यास्ते रुहः सहस्रसिंहः आत्वारुरोह इति जगत्यः विरोहितः भुरिक् यूयमुग्राः इति मारुति आत्वारुरोह इत्यति जागत गर्भा परा अनुष्टु वाचस्पते पृथ्वी पंचपदा ककुम्मति जगति रोहितो यज्ञस्य इति अतिसाक्वर गर्भाति जगति रोहितो यज्ञम इति त्रिपदा पुरः परसाक्वरा विपरीत पाद लक्ष्मा पंक्तिः। रोहित सूक्तस्य महत्वम्। उदेहि वाजिन् इति सूक्तं रोहित देवताकम्। रोहितः उद्यन् यः सूर्यस् तदात्मक इति श्रेयम्। रोहित देव साहचर्येण मरुतः इंद्रः अज एकपादः अग्निः सविता मित्रा वरुणौ क्रव्याद् अग्निः सूर्य इत्यादयो देवा अप्याहूता प्रतिपादिताश्च। रोहितस्य तथा तत्संबंधि देवानामत्र वर्णने प्रयोजनं राज्ञो राष्ट्रस्य भरणम् इति सूक्त इतस्ततो द्रष्टव्यम्। राज्यं मानवस्योत्थान विकासार्थम् आवश्यकं भवति। उत्तम राज्यस्य जना उत्तमाः भवन्ति। इदं सम्पूर्णासु सामाजिक संघटितः समुदायो वर्तते य एकस्यैव शासनस्याधीने तिष्ठति तथा च य एकस्मिन् निश्चिते भूप्रदेशं भवेत्। एतेषां विचाराणां विरोधो वेदे नास्ति। यथा विशाम्पतिरेकराट् त्वं विराज सर्वास्त्वा राजन् प्रदिशो ह्वयन्तुपसद्यः। अस्मिन् मन्त्रे राष्ट्रस्य एकराडिति पदेन एकस्यैव शासनाधिकारस्य महत्वं सूच्यते। तथैव मन्त्रस्य सर्वास्त्वा प्रदिशः पदैः भूप्रदेशस्य सीमायाः संकेतो लभ्यते। राज्यस्य कृते एव राज्ञः निर्वाचनं येन केनापि प्रकारेण राज्यस्य संरक्षणं भवेत् इत्येव प्रधानं लक्ष्यं वर्तते। रोहित सूक्ते सूर्यस्य स्तुतिः राष्ट्रस्याभरण पोषणाय च कृता वर्तते। यथा हरिः ओं मा उदेहि वाजिन्यो अप्स्वन्तरिदं राष्ट्रं प्रविशसु नृतावत् यो रोहितो विश्वमिदं जजान स त्वा राष्ट्राय सुभूतं विभर्तु। सूक्तेऽस्मिन् राष्ट्रस्य कृते एव भगवतः सूर्यनारायणस्य प्रार्थना वर्तते येन राज्यस्य शक्तिः सर्वोपरि स्थिरा स्यात्। राज्यस्य स्थिर्यार्थं कामनापि अस्यैव महत्वं प्रतिपादयति। यथा ओम रोहितोऽद्यावा पृथ्वी यदृङ्घत तेन स्वास्तविहितं तेन नाकः तेनान्तरिक्षं विमता रजांसि तेन देवा अमृतमन्वविन्दन्ना। राज्यस्य द्यावा पृथ्वी सह सम्बन्धः महत्वं च अनेन रोहित सूक्तेन व्यज्यते। यः पुरोहितो
यम राजानम इच्छेदयम राजा भूमंडलस्यैक एव राजा भवेत् अस्य क्षेत्रस्य केनापि वैरिणा न प्रतिहतं भवेत् तर्हि सः पुरोहितः रोहित साहचर्येण ये देवाः सन्ति इंद्र अज एकपादः अग्निः सविता मित्रावरुणो क्रव्यादग्नि सूर्य इत्यादयो देवानां प्रसन्नार्थं रोहित सूक्त मंत्र पाठम अहर्निशं कारयेत। रोहित सूक्तेस्मिन् अद्भुत पद प्रयोग स्थलानि परीक्षितानि। भगवतः सूर्यनारायणस्य माहात्म्यं सूक्तेषु परिकीर्तितम्। अद्भुतस्याग्नैर्वैशिष्ट्यं च द्योतितं भवति। रोहितो यज्ञस्य जनिता मुखं च रोहिताय वाचा श्रोत्रेण मनसा जुहोमि। रोहितं देवायन्ति सुमनस्य मानाः समारोहैः सामित्यैरोहयतु। रोहित सूक्ते क्वचित् रोहित एव प्रतिपाद्यमानेऽपि रोहित पदं सूर्यमेव लक्षयति। यथा अद्भुत पदम् अन्य देवता विशेषणतया कदाचित् प्रयुक्तमपि सूर्यमेव विशिष्टतया ख्यापयतीत्यवधार्यम्। क्वचिन् मन्त्रेषु रोहित पदस्य निर्वचनं रुहोरुरोह प्ररुहोरुरोह द्यावा पृथिव्यां रुरोहेति रोहित इति ध्वनितम्। सूर्यादिदेवानां स्वरूपाणि दिव्येनाभ्यन्तरेण वोन्मीलितेन चक्षुषा ग्राह्याणि। अत्र संपूर्ण सूक्तस्य व्यावहारिकं पक्षम् अवलोक्य ज्ञायते यदिदं सूक्तं सामाजिकं राजनैतिकं च पक्षं दृढयति। उदेहि वाजिनि इति प्रथम मंत्रस्य पाठः। हरिः ओं मा उदेहि वाजिन य अप्स्वन्तरिदं राष्ट्रं प्रविशसूनृतावत यो रोहितो विश्वमिदं जजान सत्वा राष्ट्राय सुवृतं विभर्तु। पदपाठः। उत एहि वाजिना यः अपस्सु अन्तः इदं मा राष्ट्रं मा प्राविश सूनृतावत यः रोहितः विश्वम् इदं जजान सः त्वा राष्ट्राय सुभृतं बिभर्तु। राष्ट्रस्य परिपालनाय नृपेषु शक्तिर्जायताम् एतदर्थं रोहित रूपः सूर्यः स्तुतः। सततगमनशीलः सूर्यः अपस्वरूपाकाश मध्यतः किरणसमूहैः सह उदितो भूत्वा सत्यनिष्ठायुक्तः स्वकीये प्रकाशैः प्राणिषु जीवनशक्तिं बिभर्ति। स एव रोहितरूप सूर्यः राष्ट्रस्य परिपालनाय भरणाय पोषणाय च नृपेषु सामर्थ्यं ददातु। उद्वाज आगन इति द्वितीय मंत्र पाठः। हरिः ओं वा उद्वाज आगनयो अप्स्वन्तर्विश आरोह त्वद्यो नयो याः सोमं दधानोप ओखधीर्गाश्चतुःपदो द्विपद आवेशयेह। पदपाठः। उद्वाजः आगन्यः आप्सु अन्तः विशः आरोह त्वत् अयोनयः याः सोमं दधानः अपः ओखधीः गाः चतुष्पदः द्वि अपदः आवेशय इह। उदीयमानः सूर्यः अत्र मंत्रे अस्मिन् स्तुतः।
उद्यन्नेव सूर्यः अपरूपेषु किरणेषु निवसन् प्रजारूपो द्विपाद चतुष्पाद प्राणिषु अन्येषु जलेषु वनस्पतिषु निखिल स्थावर जंगम जगत्सु च प्राण रूपेण जीवन शक्ति रूपेण वा प्रविष्टो वर्तते। सः रोहितः सूर्यः अस्माकं द्विपाद चतुष्पाद प्राणिषु जीवनाय शक्तिर्ददातु नृपेषु राष्ट्रं परिपालनाय सामर्थ्यं समागच्छतु। हरि ओम योजमुग्रा मरुतः पृश्निमातर इंद्रेण युजा प्रब्रह्मणीत शत्रून्ना आवोह रोहितः शृण्वन् सुदानवस्त्रिसप्तासो मरुतः स्वादु सम्मुदः। पदपाठः यूयम् उग्राः मरुतः पृश्नि मातरः इंद्रेण युजा प्रमृणीत शत्रून्ना आह वह रोहितः शृण्वत सुदानवः त्रियसप्तासः मरुतः स्वादु असम्मुदः। रोहित सूर्यदेवः मरुद्गणाः निरंतर संचलन शक्ति ही प्राप्तवन्तः। हे मरुद्गणाः पृथिव्याम् अत्यंत पराक्रमशालिनः सन्ति। जीवन शक्तिदानेन पृथिव्यां जायमानानां प्राणिनां मातृवद उपकारकाः विद्यन्ते। इंद्रेण सह दुष्टानां शत्रूणां राक्षसानां विनाशकाः भवन्तु। एतादृशी शक्तिः भवत्सु रोहित सूर्यादेव समागता विद्यते। सः रोहित सूर्यः भवतां प्रार्थनां शृणोतु। हरि ओम रुरोह रोहित आरुरोह गर्भो जनीनां जनुखामुपस्थं मा ताभिसंरब्धमन्वविन्दन् सडुर्वीर्गातुं प्रपश्यन्निह राष्ट्रमाः। पदपाठः द्रष्टव्यः। रुहः रुरोह रोहितः आरुरोह गर्भः जनीनां जानुषाम् उपस्थं मा ताभिः समरब्धम् अनु अविन्दन् षट् उर्वीः गातुं प्रापश्यन् इह राष्ट्रम् आहाह। आकाश मध्य वर्तिनः सूर्यः अत्र स्तुतः। स एव रोहित रूप सूर्यः प्रजनन शक्तिशालिनीनां मातृवतां वर्तमानानां प्रकृतीनाम् अंके विद्यमानः विद्यते। षट्साव्याकाशु ऋतुषु मध्ये स एव रोहित सूर्यः सर्वासु प्रकृतिषु वृक्षेषु लतासु औषधीषु च फल रूप गर्भो भूत्वा निखिलं जगत् विभर्ति। स एव भगवान् रोहितः अस्माकं शासकेषु नृपेषु च प्रजा जन परिपालनाय संरक्षणाय च शक्ति प्रददातु। यथा जनाः सुदिनापि पश्यन्तु सुखेन जीवन यापनं च कुर्वन्तु। हरि ओम मा आते राष्ट्रमिह रोहितो हार्षीद व्यास्थन्मृतो अभयं ते अभूत तस्मै ते द्यावा पृथिवी रेवतीभिः कावं दुहाथामि सक्वरीभिः। पदपाठः द्रष्टव्यः। आते राष्ट्रं मा इह रोहितः अहार्षीत वि आस्थत मृधः अभयं ते अभूत तस्मै
ते द्यावा पृथिवी इति रेवतीभिः कामं दुहाथाम इह सक्वरीभिः। रोहित देवः निखिलाः निधयः प्राप्ताः सन्ति। राष्ट्रस्य जागरणाय रोहित सूर्यः आकाशे देदीप्यमानः विद्यते। सः शत्रुरूप रोगाणां रात्रेः अंधकाराणां च दूरीकृत्य राष्ट्रं स्वस्थतां निर्मयतां च ददत्। सः शत्रुरूप रोगाणां राष्ट्रेः अंधकाराणां च दूरीकृत्य राष्ट्रं स्वस्थतां निर्मयतां च ददात्। सः द्युलोकस्य पृथ्वीलोकस्य च निखिलाः निधयः प्रकाशेन सह प्रदाय प्राणिनां कामाः पूरयतु। राष्ट्रे वयं जाग्रियामः पुरोहिताः स्याम। हरि ओम। यास्ते रुहः प्ररुहो यास्त अरुहो याभिराप्रीणासि दिवमन्तरिक्षं मा तासां ब्रह्मणा पयसा वावृधानो विशि राष्ट्रे जागृहिरोहितस्य। पदपाठः। याः ते रुहः प्रअरुहः याः ते आरुहः याभिः आप्रीणासि दिवं मा अंतरिक्षं मा तासां ब्रह्मणा पयसा ववृधानः विशिः राष्ट्रे जागृहिरोहितस्य। राजानः राष्ट्रे प्रजापालन समर्था भवेयुः। इतस्तता ऊर्ध्वमदा बहुरूपेण प्रसरणशीलाः वनस्पतयः सन्ति। आसां साहाय्येन रोहितः अंतरिक्षं स्वर्गं च पुष्टं करोति। तस्य शक्तिवर्धकेन घृतेन दुग्धेन अन्नैः बहुविध प्रदायैश्च राजानः राष्ट्रं प्रजाजनं च वलिनं कृत्वा राष्ट्रे जागरिताः प्रजाजन पालन समर्था भवेयुः। हरि ओम। मायास्ते विशस्तापसाः साम्मा भूवुर्वत्साम्मा गायत्रीमानुता इहागुः तास्त्वा विशान्तु मनसा शिवेन सम्माता वत्स अभ्येतुरोहिताः। पदपाठः। याः ते विशः तपसः सम अबभूवुः वत्सं गायत्रीम् अनुताः इह आ अगुः ताः त्वा आविशन्तु मनसा शिवेन सम अमाता वत्सः अभि एतु रोहितः। रोहित रूप सूर्यस्य तपसा निखिलं जगत् जायते। सर्वाः प्रजाः गायत्री शक्त्या संपन्नाः सन् दैवीं शक्तिं लब्ध्वा आत्म प्रगतिं कुर्युः। ताः सर्वाः श्रेष्ठ कल्याणकारिण्या संकल्प शक्त्या युक्ताः सन् शिवेन मनसा भवन्तं रोहितं स्तुतिं कुर्वन्तु। यथा वत्सेः मातरं लब्ध्वा मोदते तद्वत् प्रजाजनाः रोहितं स्तुवन्तु मोदन्ते च। हरि ओम। मा ऊर्ध्वरोहितो आदिनाके अस्थाद्विश्वारूपाणि जनयन् युवा कविः तिग्मेनाग्निर्ज्योतिषा विभाति
तृतीये चक्रे राजासि प्रियाणि। पदपाठः। ऊर्ध्वः रोहितः अधिनाके अस्थात विश्वारूपाणि जनयन् युवा कविः। तिग्मेन अग्निः ज्योतिषा विभाति तृतीये चक्रे रजसि प्रियाणि। जातवेदारूपेण रोहित सूर्य एव स्तुतः। तरुणः क्रांतिदर्शी विश्वरूपं प्रकटयिता ऊर्ध्वगामिनं भूत्वा द्युलोके विराजमानः अस्ति। सा एव सुवती स्वाव्यापारे जनान् प्रेरयति। सः प्रखर किरण समूहेः युक्ता सन् रोचते। या द्युलोके निवसन्नपि प्राणिनां हितं सदा विदधाति। वयम् अपि राष्ट्रजागरणाय तं भजामः। हरि ओं मा सहस्रशृंग वृषभ जात वेदाघृताहुतः सोमपृष्ठः सुवीरः मामाहासीन्नाधितो नेतत्वा जहानी गोपोषं च मे वीरपोषं च धेहि। पदपाठः। सहस्रशृंगः वृषभः जातवेदाः घृताहुतः सोमपृष्ठः सुवीरः माहासीत् नाथितः नयित त्वा जहानि गोपोषं च मे वीरपोषं च धेहि। सहस्र संख्याकैः किरण समूहैः युक्तः मनोरथानां पूरयिता रोहित रूप जातवेदाः सूर्यः घृताहुतिभिर्जजमानौ आहुतः। घृत सोम पृष्ठः कुलीन संततिदाता सर्वत्रस्मान् कदापि नहि त्यजतु। वयमपि स्तुतिवाक्यैः सदा भजामः। भवानपि राष्ट्रे जनान् गोपालन समर्थान् सन्तति रक्षकाञ्च करोतु। एतदर्थं त्वां भजामहे। हरि ओं मारोहितो यज्ञं व्यादधात विश्वकर्मणे तस्मात् तेजांस्युपमे मान्यागुः। ओचेयं तेनाभिम्भुवनस्याधि मज्मनि। पदपाठः। रोहितः जज्ञं व्यादधात विश्वकर्मणे तस्मात् तेजांसि उपमा इमानि आगुः। वोचेयं ते नाभिम्भुवनस्य आदिमज्मनि। रोहित रूप सूर्यः सर्वस्य विश्वस्य सत्कर्मेभ्यः यज्ञीय विज्ञानानामन्वेषणं चकार। तस्य महिम्ना यज्ञीय भावनायैः सर्वे तेजस्वी गुणास्माकं मध्ये आजग्मुः। वयं यज्ञानां ज्ञातारः भवेयुः। भवता सूर्यदेवस्य महती कृपा वर्तते। वयम् आहुतिभिः रोहित सूर्यम् उपासयाम। अथर्ववेदस्य अस्याः सौनकीय संहिताया गोपत ब्राह्मणे कौशिक वैतान नाक्षत्र आंगिरस शांतिक कल्पानुसारेण अनुवाक सूक्त मंत्राणां विनियोगो विभिन्नेषु शांतिकेषु पौष्टिकेषु च कर्मसु दृश्यते। तथा रोहित सूक्तेस्मिन् ग्राम नगर दुर्ग राष्ट्राणां शत्रुतो अभिरक्षणार्थं पशुपुत्र धन धान्य प्रजाकरितुर्गादि संपत् साधनार्थं च प्रार्थना वर्तते। यत्कामो ऋषिर् मंत्रद्रष्टा वा भवति यस्यां देवतायाम् आर्थपत्यम् इच्छता स्तुतिः प्रयुज्यते सा देवता तस्य मंत्रस्य भवति। अत्र उदेहि वाजिन इति सूक्तं रोहित देवताकं। रोहित साहचर्येण मरुतः इंद्रः अजः एकपादः अग्निः सविता मित्रावरुणौ क्रव्यात् अग्निः सूर्यश्च इत्यादयो देवा
आप्याहुता वर्णिताश्च। उदेहि वाजिन इति रोहित सूक्तस्य ब्रह्मा ऋषिः आध्यात्मिका मंत्राः सन्ति। रोहित सूक्तम् अवलंब्य वेद पदार्थ निरूपणम अथर्व शब्दस्य निर्वचनम व्युत्पत्तिश्च रोहित सूक्तस्य ऋषिः देवताश्च रोहित सूक्तोक्त मंत्राणाम प्रतिपाद्य विषयाश्चेत्यादीनां विषयाणां वेद मूलको विमर्शो अत्रोल्लिखितः। अस्मिन् पाठे अथर्वेदोक्त रोहित सूक्तस्य आध्यात्मिकं सामाजिकं राजनैतिकञ्च अध्ययनं तथा च तत्रोपवर्णितानां ऐहिक आमुष्मिक लौकिक पारलौकिक फलप्रदातॄणां विषयाणां च अध्ययनं भवता कृतम्। अग्रिमे पाठे भवान् अथर्ववेदस्य कुन्ताप सूक्तस्याध्ययनं करिष्यति। धन्यवादः।